प्रभात मित्राणि नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च संस्कृत समाचारं श्रोतु साम्प्रतं वार्ताः श्रूयन्ताम्। अयोध्यायां प्रधानी मोदी अयोध्याधाम लोकसभायाः निर्वाचननिमित्तं भारतीय जनता पक्षस्य परतया महत्प्रमाणे प्रचारं कुर्वन् प्रधानी मोदी भानुवासरे सायम् उत्तरप्रदेशस्य पवित्रपुरीम् अयोध्यां समागत्य श्रीराममन्दिरं समदृश्यत। तदा बालरामाय नीराजनम् अकरोत्। अस्मिन् सन्दर्भे उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः श्रीराम जन्मभूमि तीर्थ क्षेत्र न्यासस्य पदाधिकारिणः पुरोहिताः अधिक संख्यया श्रीराम भक्ताः आसन्। जनवरी 22 दिनाङ्के श्रीराम प्राण प्रतिष्ठानन्तरं प्रधानिनो आद्यं सन्दर्शनम् इदं तथा प्रधानी किलोमीटर द्वयं मार्ग शोभायात्राम् अकरोत्। शोभायात्रायां बाबरी मस्जिद इत्यस्य आवेदकः इकबाल अंसारीरपि आसीत्। मे 27 दिनाङ्के अयोध्यायां निर्वाचनं भविष्यति। तदा भासमान प्रधानी भवतां पुत्राणां प्रगतये मोदी योगी च निर्वाचनं सम्मुखीकुर्वन्तौ स्वः। अहं बाल्ये चायवितरकः चेदपि कुटुम्बसदस्येभ्यः उन्नताधिकारः दापनीयः इति शृङ्खलां निष्कास्य उन्नतस्थानम् आरूढवान्। एवं 47 वर्षे भवतां पुत्रापि प्रधानी मुख्यमंत्री वा भवेयुः इति भारतवासिनो कथयत्। अपि च स्वातन्त्र्यप्राप्तेः अनन्तरं 75 वर्षाणि कांग्रेस पक्षः कुटुम्बस्य तुष्टीकरणं कुर्वन् अल्पसंख्याकान् प्रेरयन् अयोध्या समस्यां सजीवाम् अरक्षत्। सा समस्या इदानीं भारतीय जनता पक्षेण परिहृता अभवत् इति असूचयत्। श्रोतारः अग्रे सरामः। पाक जयतु देश विरोधी न वा। सूरजपुरम छत्तीसगढ़ कांग्रेस पक्षे देश विभजनं पाकिस्तान परतया घोषणा कृता चेदपि यः कोऽपि मुखं न उद्घाटयत्। एषः व्यवहारः देश विरोधी न वा। बेंगलुरु ग्रामांतर सांसद DK सुरेशः देश विभजनस्य वाचम् अवदत्। परं कांग्रेस पक्षस्य अध्यक्षः खर्गे तद्विषये किमपि उत्तरं न प्रादात्। कर्णाटकस्य विधानसभायां पाकिस्तान जयतु घोषणे श्रुतेऽपि किमपि उत्तरं नागतम्। एतत् सर्वं देश विरोधी कार्यं न वेति। भारतीय जनता पक्षस्य अध्यक्षः JP नड्डा वागाक्रमणम् अकरोत्। छत्तीसगढ़ प्रान्ते सूरजपुरे निर्वाचन सभायां JP नड्डा भागं स्वीकरोत्। अपि च कांग्रेस पक्षः स्वमूले एव देश विरोधी कार्याणि अपोषयत्। ते तु मुस्लिम पोषणं कुर्वन्त एव वर्तन्ते। ते दलित आदिवासी ओबीसी नाम रक्षणम् आकृष्य तत् मुस्लिमेभ्यः यच्छन्तः सन्ति इति अकथयत्। श्रोतारः अग्रे सरामः। कांग्रेस शासिका भारतीय जनता पक्षं प्रति भोपाल मध्य प्रदेशस्य कांग्रेस शासिका निर्मला सप्रे भानुवासरे मुख्यमन्त्रिणो मोहन यादवस्य सम्मुखे भारतीय जनता पक्षं प्राविशत्। लोकसभायाः निर्वाचन घोषणस्य अनन्तरं नीतिसंहितायाः कार्यान्वयनानन्तरं कांग्रेस पक्षतः भारतीय जनता पक्षं प्रविष्टा तृतीया वर्तते। कांग्रेस पक्षः तत्त्वहीनो वर्तते। प्रधानी नरेंद्र मोदी मुख्यमंत्री मोहन यादवयोः अभिवृद्धिकार्येषु मां योजयितुम् इच्छुकाः सति भाजपक्षं प्राविशम् इति निर्मला अकथयत्। द्विचक्रिका चालकानाम् आतपात् रक्षणम् द्विचक्र चालकानाम् आतपात रक्षणम्
भारते अधुना आतपस्य तापमानः वर्धितोऽस्ति। अस्मिन् वर्षे अत्यन्तं गरिष्ठतापमानं वर्तते। उष्णतायाः वर्धनेन द्विचक्रवाहनानि चालकाः बहिः आनेतुं न इच्छन्ति। एतादृश परिस्थितौ पुदुचेरी लोकोपयोगी विभागः आतपात् द्विचक्रचालकानां रक्षणाय यातायात संकेत समीपे हरित जवनिकां स्थापितवान् अस्ति। एतस्याः चालकेभ्यः आतपात् रक्षणं भवति। एतत् कार्यं सर्वे अश्लाघन्। तृतीयवारं बाह्याकाशाय सुनीता विलियम्स वाशिंग्टन भारतस्य मूलीया विश्वविख्याता गगनयात्री सुनीता विलियम्स इदानीं बाह्याकाशम् ऊडयितुं सिद्धा अस्ति। अद्य प्रचलिते उड्डयने अन्ताराष्ट्रिय बाह्याकाश स्थानात् केनेडी केन्द्रात् प्रातः 8:43 प्रयाणं करोति। सा नूतनतया निर्मितायां बाह्याकाश नौकायां गगनयात्रां करोति। स्वस्य तृतीयवारं गगनयात्राविषये अन्ताराष्ट्रिय बाह्याकाश संस्थां मया आगते मम गृहं पुनरागतवती इव अनुभवभवत् इति अवोचत्। इदानीं नूतन बाह्याकाश नौकायां गच्छामि इति भयं भवति इत्यपि सा अकथयत्। विराट कोहलिना 12,500 धावनेतिहासः। बेंगलुरु धावने यन्त्रम् इति एव प्रथितः कोहली विराटः इदानीं IPL द्वारा अन्यम् इतिहासम् अनिर्मात्। एषः T20 इत्याख्यवल्लकन्दुकक्रीडायां 12,500 धावनानि पूर्णं कृत्वा एतत् साधनां कृतवान्। अद्य यष्टिक्षेपकः इति कीर्तिम् अभजत। शनिवासरे बेंगलुरु नगरस्य चिन्नस्वामी क्रीडाङ्गणे गुजरात टाइटन्स नामक गणं विरुध्य IPL स्पर्धायां कोहली एतत् साधनाम् अकरोत्। यष्टिक्षेपकानां स्वर्ग इति कथ्यमानं चिन्नस्वामी क्रीडाङ्गणं नवेतिहासम् असृजत्। इदानीम् IPL मध्ये 100 षटक प्राप्तं द्वितीयं क्रीडाङ्गणम् इदं सञ्जातम्। प्रिय श्रोतारः, अद्यतनीया वार्ता अत्रैव समाप्यते। मिलामः पुनः भिन्न वार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। जयतु संस्कृतम, जयतु भारत। साथियों, यदि आप पहली बार इस चैनल को देख रहे होंगे तो सब्सक्राइब करेंगे और बेल आइकन बटन को ऑन करेंगे और प्रतिदिन आप संस्कृत में समाचार सुनेंगे। नमो नमः।